भारतं पूर्वम् इदानीं च श्रीनगरं सुन्दरं प्रसन्नं च श्रीनगरं जम्मू-काश्मीरराज्यस्य राजधानी श्रीः इत्येतस्य सम्पत्तिः शोभा सौभाग्यं प्रसन्नता इत्यादयः अनेके अर्थाः श्रीनगरं तान् सर्वान् अर्थान् अपि द्योतयति एतद्योतनं न नाममात्रेण अपि तु वस्तुतः अपि तादृशः विशेषानुग्रहः श्रीनगरे प्रकृत्याः समुद्रतलात् 68,017 मीटर् उन्नते स्थले स्थितं श्रीनगरं दलसरोवरेण असङ्ख्यैः उद्यानैः च शोभते। झेलम् नदी एतां शोभां विभूषयति। काश्मीरविषये ऐतिह्यम् एवं श्रूयते। पूर्वं स च प्रदेशः जलमयः आसीत् तत्र जलोद्भवः नाम राक्षसः निवसति स्म जलम् एव दुर्गं तस्य तत्र वसन् सः हठात् आक्रमणेन परितः स्थितान् प्रदेशान् लुण्ठयित्वा नाशयित्वा च जलं शरणं गच्छति स्म यावत् सः जले तिष्ठति तावत् तं कोऽपि संहर्तुं न अर्हति स्म तादृशः विशेषवरः प्राप्तः आसीत् तेन महर्षिः कश्यपः राक्षसस्य एतत् रहस्यं ज्ञातवान् सः विशेषशक्तियुक्तस्य हलस्य साहाय्येन जलाशयस्य जलसङ्ग्रहं निवारितवान् यदा तत्र जलं नास्थितं तदा राक्षसः शक्तिहीनः सन् मरणं प्राप्तवान् इति ऐतिहासिकग्रन्थत्वेन प्रसिद्धा कल्हणविरचिता राजतरङ्गिणी वदति यत् श्रीनगरं साम्राजा अशोकेन प्रतिष्ठापितम् इति एतत् प्रतिष्ठापनीयम् इति तस्मै प्रेरणां दत्तवती तदीया पुत्री चारुमती कदाचित् पित्रा सह एतत् स्थलम् आगता सा दलसरोवरस्य सौन्दर्यं दृष्ट्वा साभिलाषम् उक्तवती अहो ध्यानार्थं सुयोग्यं स्थलम् एतत् इति एतेन स्फूर्तिं प्राप्य अशोकः अत्र एकं बौद्धविहारं निर्मापितवान् गच्छता कालेन विहारं परितः नगरं प्रवृद्धम् श्रीनगरम् इत्येतत् नाम केन कृतम् इति तु न ज्ञायते स्थलपुराणं ज्ञापयति यत् एतस्य नगरस्य पुरातनं नाम सूर्यनगरम् इति आसीत् इति सप्तचत्वारिंशत्यधिकनवदशतमे वर्षे भारतं यदा स्वतन्त्रं जातं तदा जम्मूकाश्मीरराजः सूचितः यत् भवद्देशः पाकिस्थाने अन्तर्भवेत् उत भारते इति निर्णयाधिकारः भवतः एव इति यावत् सः अन्तिमनिर्णयं न प्राप्तवान् ततः पूर्वम् एव पाकिस्थानसैन्यं पर्वतीयजनान् प्रचोद्य आक्रमणम् अकरोत् अनन्यशरणः राजा भारतस्य अङ्गताम् अङ्गीकृतवान् भारतीयसैन्येन पाकिस्थानीयाः आक्रमकाः यथायोग्यं दण्डिताः तत्काले लडाखजनपदस्य भूयान् भागः पाकिस्थानाधीनत्वेन स्थितः अभवत् संयुक्तराष्ट्रसङ्घेन मध्ये प्रविश्य युद्धस्थगनादेशः दत्तः यत् विभाजनरेखा लेखनीया इति अभ्यर्थितं यत् तस्य फलम् एव एतत् काश्मीरस्य शान्तेः भङ्गार्थं पाकिस्थानेन निरन्तरप्रयत्नाः क्रियमाणाः सन्ति इति तु जगत् एव जानाति भयोत्पादकानां प्रोत्साहनेन भाटकसैनिकान् वाममार्गेण काश्मीरं प्रति प्रेषणेन च पाकिस्थानं भारतस्य सहनां परीक्षते भीत्या अगतिकगत्या वा न ज्ञायते पाकिस्थानस्य उग्रवादिप्रोत्साहनप्रवृत्तौ ह्रासः दृश्यते येषु दिनेषु काश्मीरे दर्शनीयानि स्थलानि सन्तः अनेकानि चरिष्मा साही निशात् बाग शालिमार बाग
इत्यादीनि उद्यानानि हरिपर्वत शङ्खपर्वतादीनि च तेषु अन्यतमानि। शङ्खपर्वतशिखरे शङ्कराचार्यः श्री अरविन्दवर्यः च ध्यानं कृतवन्तौ इति श्रूयते। अत्रत्ये हजरत् बाल् मन्दिरे प्रवादिनः महम्मदस्य पवित्रः केशः रक्षितः अस्ति। वसतिगृहैः, नौकागृहैः, अन्यैः आनुकूल्यैः च उपेतम् आधुनिकं श्रीनगरं सदापि यात्रिणः स्वागतीकरोति। प्रवासोद्यमः एव एतस्य नगरस्य आयमूल्यम्। एतत् परिसरे अनेकाः शैक्षणिकसंस्थाः अपि विराजन्ते। जम्मू-काश्मीर विश्वविद्यालयः, काश्मीर विश्वविद्यालयः, शोर-ए-काश्मीर स्मारक कृषिविज्ञान तन्त्रज्ञान विश्वविद्यालयः इत्यादयः। अन्ये बहवः महाविद्यालयाः, अनेकानि विद्यासंस्थानानि च अत्र विराजन्ते। अत्रत्यं हस्तौद्यमकौशलम् अपि जगत्प्रसिद्धम् एव। मृदुवस्त्रकटनिर्माणे, ऊर्णवस्त्रनिर्माणे, रङ्कवसज्जीकरणे, काष्ठशिल्पे च तत्रत्यानां कौशलम् अत्यपूर्वम्। अत्र प्राप्यमाणाः पुष्पकेसराः सुगन्धद्रव्यं च पाके, सुगन्धद्रव्यनिर्माणे, औषधनिर्माणे च विशेषतः उपयुज्यन्ते।